अथ श्री शनि कवचम्। अस्य श्री शनैश्चर कवचस्तोत्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, संबीजं वाङ्शक्तिः, यं कीलकं। मम शनैश्चर कृत पीड़ा परिहारार्थे जपे विनियोगः। ध्यानं चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनि कवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे। वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च। नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात् इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा। सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन्। मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाचः। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु। पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनि कवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय सितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनि कवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः। त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्री शनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावत् चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोधर्मुकुटाभासं नीलग्रेध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृघ्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं। शनैश्चरः शिरो रक्षन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुच्छिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री पद्मपुराणे श्रीशनिकवचम्। अथ श्री दशरथकृतं शनिस्तोत्रम्। दशरथ उवाच। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरः यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनि प्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो। वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालद्रंष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टिः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकितः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरीर्ग्रहराजो महाबलः।